श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि मानातीतप्रतितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजगणो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुष्ठविकपहिमप्रार्थिनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजगणो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुष्ठविकमहिमप्रार्थिनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये आविर्भावः कलशजलधावध्वरे वापि यस्याः स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवरमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञेरणवधिगुणास्तूयसे सा कथं त्वम् स्तोतव्यत्वं दिशति भवति देहिभिस्तूयमाना तामेव त्वामनितरगतिस्तोतुमाशंसमानः सिद्धारम्भः सकलभुवनः श्लाघनीयो भवेयम् सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात् यत्सङ्कल्पात् भवति कबले यत्र देहिन्यमीषाम् जन्मस्थेम प्रणयरचना जङ्गमानाम् तत्कल्याणं किमपि यभिनामेकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलाक्षासराङ्कम् निष्प्रत्यूह प्रणयघटितं देवि नित्यानपायम् विष्णुस्त्वं चेत्यनवधिगुणम् द्वन्द्वमन्योन्यलक्ष्यम् शेषश्चित्तं विबलमनसां मौलगश्च श्रुतीनाम् सम्पद्यन्ते विहरणविधो यस्य शय्या विशेषाः उद्देश्यत्वं जननि भजतो रुज्जितोपाधिगन्धम् प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमानः नावच्छेदं भजति महिमा नर्तयन् मानसन्नः पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धम् मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदम् विश्वाधीशप्रणयिनि सदा बिभ्रमद्यूतवृत्तौ ब्रह्मेशाद्याददति युवयो रक्षसारप्रचारम् अस्येषाणात् त्वमसि जगतः संश्रयन्ती मुकुन्दम् लक्ष्मीः पद्मादलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपनान्येव मावर्तयन्तः नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथम् किन्तेरन्तः कलकमहिनैः किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्ये विहरति हरो सम्मुखीनां श्रुतीनां भावारूढो भगवति युवां दम्पती दैवतं नः आपन्नार्तिप्रशमनविधो बद्धति इक्षश्च विष्णोः आचक्षुस्त्वां प्रियसहचरीमैकमत्योपपन्नाम् प्रादुर्भावैरपि समतनुः प्रार्थमन्वीयसे त्वम् दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः धत्ते शोभां हरिवरकते तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरणता तप्तजाम्बूरदाभा यस्यां गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरि विभ्रमं व्यक्तगस्ते आसंसारं विदतमखिलं वाङ्मयं यद्विभूतिः यद्ब्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्यां नित्यं नगनशतकैरेकलक्षो महेन्द्रः पद्मे तासां परिणतिरसो भावलेशैस्त्वदीयैः
अग्रे भर्तुः सरसिजमगे भद्रपीठे निषण्णाम् अम्भोराशेरजगतसुधा सम्प्लवादुत्थिता त्वाम् पुष्पासारस्थगितभुवनेः पुष्कलावर्तकाद्यैः क्लुप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थाम् शापाः क्रान्ता शरणमगमन् सावरोधाः सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदम् लक्षितम् त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयाम् सम्पदम् निर्विशन्ति आर्तत्राणवृतिभिरभृता सारनीलाम्बुवाहैः अम्भोजानामुषसि पिशितामन्तरङ्गैरपाङ्गैः यस्याम् दिशि विहरते देवि दृष्टिस्त्वदीया तस्यामहमहमिकाम् तन्वते सम्पदोघाः योगारम्भत्वरितमनसो युष्मदैकान्तियुक्तम् धर्मम् प्राप्तुम् प्रतपमिह ये धारयन्ते धनायाम् तेषाम् भूमेर्धनपतिगृहादम्बरादम्बुधेर्वा धारानिर्यान्त्यधिकमधिकम् वाञ्छितानाम् वसूनाम् श्रेयस्कामाः कमलनिलके चित्रभाम्नाय वाचाम् चूडापीडम् तव पदयुगम् चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विडः सञ्चरन्ति ऊरीकर्तुम् कुशलमखिलम् जेतुमादीनरातीन् दूरीकर्तुम् दुरितनिवहम् त्यक्तुमाद्यापविद्याम् अम्बस्तम्बावधिकचरणग्रामसीमान्तरेखाम् आलम्बन्ते विबलमनसो विष्णुकान्ते जगान्ते जाताकाङ्क्षा जननियुवयोरेकसेवाधिकारे मायालीडम् विभवमखिलम् मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशबरफलम् वैदिकम् धर्मसेतुम् सेवे देवि त्रिदशमहिला मौलिमालार्चितम् ते सिद्धिक्षेत्रम् शमितविपदाम् सम्पदाम् पादपद्मम् यस्मिन्नेशन्नमितशिरसा यापयित्वा शरीरम् वर्तिष्यन्ते विदमधिपते वासुदेवस्य धन्याः सानुप्रासप्रकटितदके सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः घर्मे तापत्रकविरचिते गाढतप्तम् क्षणम् माम् आकिञ्चन्यग्लपितपनगैरार्द्रगेथाः कटाक्षैः भावाः सर्वे भगवति हरो भक्तिबुद्वेलयन्तः याचे किन्त्वामहमिह यतः शीतलोदारशीला भूयो भूयो दशसि महताम् मङ्गलानाम् प्रबन्धान् माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातस्तोऽहम् जननीवयोरेकलक्ष्यम् दयायाः दत्तो युष्मत्परिजनदया देशिकैरप्यतस्त्वम् किम् ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणानामविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसाम् मौलिमन्दारमाला सम्पद्दिव्याम् मधुविजगणः सन्निधत्ताम् सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः कल्याणानामविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसाम् मौलिमन्दारमाला सम्पद्दिव्याम् मधुविजगणः सन्निधत्ताम् सदा मे सैषा देवी सकलभुवनप्रार्थना कामधेनुः उपचितगुरुभक्तेरुत्थितम् वेङ्कटेशात् कलिकलुषरिवर्त्ये कल्पमानम् प्रजानाम् सरसजनिलयाया स्तोत्रमेतत्पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति उपचितगुरुभक्तेरुत्थितम् वेङ्कटेशात् कलिकलुषरिवृत्ये कल्पमानम् प्रजानाम् सरसजनिलयाया स्तोत्रमेतत्पठन्तः
सकलकुशलसीपाः सार्वभौमा भवन्ति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।